दशमोऽध्यायः ध्यानम् ॐ उत्तप्त हेमरुचिरां रविचन्द्रवहनीं एत्रां धनुषशरयुतां पुष्पाशूलम् रम्यर्भुजश्च दधतीं शिवशक्तिरूपां कामेश्वरी हृदि भजामि धृतेन्दुलेखां ॐ ऋषिरी उवाच नेशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रविद्वचः बलावले पाददृष्टे त्वं मा दुर्गे गर्वमावह अन्यसां बलमाश्रित्य युध्यसे अतिमानिनी देव्य उवाच एकैवाह जगत्यत्र द्वितीया का ममा परा पश्यैता दुष्टम एव विशन्त्यो मद्विभूतयः ततः समस्तास्ता दिव्यो ब्रह्माणि प्रमुखालयं तस्या दिव्यास्तनौ जगमुर् एकैवासी तदम्बिका दिव्युवाच अहं विभूत्या बहुभिर्इहारुपर्यदस्थिता तत्संहृत्यं मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिरिवाच ततः प्रावृते युद्धं दिव्यः शुम्भस्य चोभयोः पश्यतां सर्वदेवानां असुराणां च दारुणं शरवर्षहिषितैः शस्त्रैः तथास्त्रैश्चैव दारुणैः तयोर्योद्धूमभुद्भूयः सर्वलोकभयङ्करं दिव्यान्यस्त्राणि शतसु मुमुचियान्यथाम्बिका बभञ्जातानि दैतेन्द्रस्तत्प्रतिघातकर्त्रिभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जालील्यैवोग्र हुङ्कारोच्चारणादिभिः ततः शरशतैर्देवीम् आच्छादयत सुसुरः सापि तत्कूपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैतेन्द्रस्तथा शक्तिमथा ददे चिक्षेदा देवी चक्रेण तमप्यस्य करिस्थितां ततः खड्गम् उपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गम् चिक्षेद चण्डिका धनुर्मुक्तैः शितैमानैश्चर्मचर्ककरामलं हताश्वः स तदा दैत्यश्छिन्नधन्वा विशारथिः जग्राहमुद्गरं घोरम् अम्बिकानिघनोद्यतः चिक्षेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि स्वभ्यधावतां मुष्टिम् उदम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवः दिव्यास्तं चापि सा देवी तलेनोरस्य ताडयत तलप्रहाराभिहतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योचैर्देवीं गगनमस्थितः तत्रापि स निराधारा युयुधे तेन चण्डिका नियूधं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सीधा मुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पत्य भ्रामयामास चिक्षेपधरणितले सक्षिप्तो धरणीं प्राप्य मुष्टिम् उद्दम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिकानि धनिक्षया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भीत्वा शूलेन वक्षसि स गता सुः पपातुर्व्यां देवी शूलग्रवीक्षतः चालायन सकलां पृथिवीं साब्धिं द्वीपां सपर्वतां ततः प्रसन्नम् अखिलं हते तस्मिन् दुरात्मने जगत्स्वास्थ्यमतीवाप निर्बलं चाभवन्नभः उत्पात्य मेघाः शुल्काये प्रागा संस्ते शमं ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणः सर्वे हर्षनिर्भरमानसाः
बभूर्निहते तस्मिन् गंधर्वा ललितम् जगुः अवादयंस्तथैवान्ये नन्दृतुश्चाप्सरोगणाः वभुः पुण्यस्तथा वाताः सुप्रभो भुद्दिवाकरः जज्ज्वलुश्चाग्नयः शान्ता शान्ता दिग्जनुतस्त्वनाः। ओम श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्मये शुंभवधो नाम दशमोऽध्यायः।